श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे दशमः सर्गः। ततः प्रत्युषसि प्राप्ते प्राप्तधर्मार्थनिश्चयः राक्षसाधिपतेर्वेश्म भीमकर्मा विभीषणः। शैलाग्रचयसङ्काशम् शैलशृङ्गमिवोन्नतम् सुविभक्तमहाकक्ष्यम् महाजनपरिग्रहम् मतिमद्भिः महामात्रैः अनुरक्तैरधिष्ठितम् राक्षसैश्चाप्तपर्याप्तैः सर्वतः परिरक्षितम्। मत्तमातङ्गनिश्वासैः व्याकुलीकृतमारुतम् शङ्खघोषमहाघोषम् तूर्यनादानुनादितम्। प्रमदाजनसम्बाधम् प्रजल्पितमहापथम् तप्तकाञ्चननिर्योहम् भूषणोत्तमभूषितम्। गन्धर्वाणामिवावासम् आलयम् मरुतामिव रत्नसञ्चयसम्बाधम् भवनं भोगिनामिव। तं महाभ्रमिवादित्यः तेजो विस्तृतरश्मिमान् अग्रजस्यालयं वीरः प्रविवेश महाद्युतिः। पुण्यान् पुण्याः घोषांश्च वेदविद्भिरुदाहृतान् शुश्रावसुमहातेजाः भ्रातुर्विजयसंश्रितान्। पूजितान् दधिपात्रैश्च सर्पिर्भिः सुमनोक्षतैः मन्त्रवेदविदो विप्रान् ददर्श सुमहाबलः। स पूज्यमानो रक्षोभिः दीप्यमानः स्वतेजसा आसनस्थं महाबाहुः ववन्दे धनदानुजम्। स राजदृष्टिसम्पन्नम् आसनं हेमभूषितं जगामसमुदाचारं प्रयुज्याचारकोविदः। स रावणं महात्मानं विजने मन्त्रिसन्निधौ उवाच हितमत्यर्थं वचनं हेतुनिश्चितम्। प्रसाद्य भ्रातरं ज्येष्ठं सान्त्वेनोपस्थितक्रमः देशकालार्थसंवादी दृष्टलोकपरावरः। यदा प्रभृति वैदेही सम्प्राप्ते मां पुरीं तव तदा प्रभृति दृश्यन्ते निमित्तान्यशुभानि नः। सस्फुलिङ्गः सधूमार्चिः सधूमकलुषोदयः मन्त्रसन्धुक्षितोऽप्यग्निः न सम्यगभिवर्धते। अग्निष्ठेष्वग्निशालासु तथा ब्रह्मस्थलीषु च सरीसृपाणि दृश्यन्ते हव्येषु च पिपीलिकाः।
गवां पयांसि स्कन्नानि विमदा वीरकुञ्जराः दीनमश्वाः प्रहेषन्ते न च ग्रासाभिनन्दिनः खरोष्ट्राश्वतराराजन् भिन्नरोमाः स्रवन्ति नः न स्वभावेव तिष्ठन्ते विधानैरपि चिन्तिताः वायसाः सङ्घषः क्रूराः व्याहरन्ति समन्ततः समवेताश्च दृश्यन्ते विमानाग्रेषु सङ्घषः गृध्राश्च परिलीयन्ते पुरीमुपरिपिण्डिताः उपपन्नाश्च सन्ध्ये द्वे व्याहरन्त्य शिवं शिवाः क्रव्यादानां मृगाणां च पुरद्वारेषु सङ्घषः श्रूयन्ते विपुलाघोषाः सविस्फूर्य धुनिस्वनाः तदेवं प्रस्तुते कार्ये प्रायश्चित्तमिदं क्षमं रोचते यदि वैदेही राघवाय प्रदीयताम् इदं च यदि वा मोहात् लोभाद्वा व्याहृतं मया तत्रापि च महाराज न दोषं कर्तुमर्हसि अयं च दोषः सर्वस्य जनस्यास्योपलक्ष्यते रक्षसां राक्षसीनां च पुरस्यान्तःपुरस्य च श्रावणे चास्य मन्त्रस्य निवृत्ताः सर्वमन्त्रिणः अवश्यं च मया वाच्यं यद्धृष्टमपि वा श्रुतम् सम्प्रधार्य यथा न्यायं तद्भवान् कर्तुमर्हति इति स्म मन्त्रिणां मध्ये भ्राता भ्रातरमूचिवान् रावणं राक्षसश्रेष्ठं तथ्यमेतद्विभीषणः हितं महार्थं मृदुहेतुसंहितं व्यतीतकालायति सम्प्रतिक्षमं निशम्य तद्वाक्यमुपस्थितज्वरः प्रसङ्गवान् उत्तरमेतदब्रवीत् भयं न पश्यामि कुतश्चिदप्यहम् न राघवः प्राप्स्यति जातु मैथिलीम् सुरैः सहेन्द्रैरपि सङ्गतः कथं ममाग्रतः स्थास्यति लक्ष्मणाग्रजः इतीदमुक्त्वा सुरसैन्यनाशनः महाबलः संयति चण्डविक्रमः दशाननो भ्रातरमाप्तवादिनं विसर्जयामास तदा विभीषणम् इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 10मः सर्गः।